うん। इदानीं पञ्चत्रिंशत्तमकारिका अभ्यासः इति प्रमाणमधिकृत्य प्रतिपाद्य तदेव अन्तिमम् अस्माभिः तद्दिने कृतम् अन्तिमे वर्गे। तदनन्तरं पुनः एकनिमेषं रैट् षट्त्रिंशत्तमकारिका अस्ति। षट्त्रिंशत्तमकारिका अदृष्टम् इति प्रमाणम् अधिकृत्य प्रवृत्ता अस्ति। तत्र एतं विषयं तत्र प्रतिपादयति। अदृष्टम् इति प्रमाणं तस्य विषये प्रतिपाद्यते। वयम् आरम्भं कुर्मः इति मन्ये। ततः अहमेकवारं पठामि, भवन्तः अपि पठन्तु। प्रत्यक्षमनुमानं च व्यतिक्रम्य व्यवस्थिताः पितृरक्षपिशाचानां कर्मजायेव सिद्धयः। पुनरेकवारं पठामः। प्रत्यक्षमनुमानं च व्यतिक्रम्य व्यवस्थिताः पितृरक्षपिशाचानां कर्मजायेव सिद्धयः। तत्र अत्र प्रतिपाद्यविषयः अस्ति अदृष्टमिति। अदृष्टप्रमाणम् अत्र प्रतिपाद्यते। अदृष्टमित्यस्य वस्तुतः अत्र आशयः एवमस्ति, केचन अदृष्टजन्यशक्तयः भवन्ति। यदा उदाहरणाय ये मान्त्रिकाः यत् सर्वं कुर्वन्ति तादृशं, यदा किञ्चित् अद्भुतकार्याणि केचन कुर्वन्ति, तो कीदृशमस्ति इत्युक्ते यदा वयं वदामः भूतप्रेत इत्यादि इत्यादि केचन वदन्ति, केचन तत्र तादृश सिद्धयः भवन्ति केषाञ्चन इति वदन्ति। तस्मिन् विषये वदति तत्र अन्ये एतस्मिन् विषये वयम् इदानीं पर्यन्तं कुत्रापि तादृश प्रमाणरूपेण तु अस्माभिः न दृष्टमस्ति। एतत् किञ्चित् अलौकिकमस्ति, तत्र किञ्चित् भिन्नम् एतदस्ति इति तत्र एतत् किमिच्छति इत्युक्ते ऋषीणामपि यत् ज्ञानमस्ति तद् वस्तुतः अस्ति। एव कथमित्युक्ते प्रत्यक्ष अनुमानाद् व्यतिरिच्यं यत्किमपि अस्ति। यदा पितरः इति ये मृताः भवन्ति तेषाम् आत्मानः इति वदन्ति, रक्षः पिशाचाः तेषामपि शक्तिविषये तत्र वदति। तदपि किं भवति, अनुमानेन तत् कर्तुं न शक्यते इति वदति। तत्र अदृष्टप्रामाण्यम् अस्ति इति वदति। तद् अदृष्टमस्ति, तद् वयम् एवं प्रत्यक्षं वा अनुमानेन वा तत् कर्तुं न शक्यते इति आचार्यः अत्र वक्तुम् इच्छति। तत्र पश्यामः वयं तत्र एतस्य अवतारिकां वयं पश्यामः। अलौकिकस्यापि ज्ञानस्य आगममूलकत्व उपपादनाय अदृष्टविशेषजन्यत्वम् आख्यातुम् अदृष्टविशेषजन्यं पित्रादीनाम् अलौकिकम् आर्षज्ञानम् आह इति तत्र अवतारिका। अलौकिकस्यापि आर्षज्ञानस्य अर्थात् आर्षज्ञानस्य ऋषीणां ज्ञानस्य तद् वस्तुतः अलौकिकमस्ति, लौकिकं नास्ति। अलौकिकस्य अपि आर्षज्ञानस्य किमस्ति? आगममूलकत्व उपपादनाय, तस्य आगममूलकत्वम् अर्थात् ऋषीणां ज्ञानम् आगममूलकमस्ति इति दर्शयितुं किं करोति? आगममूलकत्व उपपादनाय आचार्यः किं करोति? अत्र अदृष्टविशेषजन्यत्वम्, अत्र विशिष्टम् एकं ज्ञानं प्रमाणम् अदृष्टनामकम् अदृष्टविशेषजन्यत्वम् आख्यातुम् अदृष्टविशेषजन्यं पित्रादीनाम् अलौकिकम् आर्षज्ञानं दर्शयति। कारणम् अलौकिकम् आर्षज्ञानं तु भवत्येव, तर्हि तद्विवरणार्थं तत्र आचार्यः पित्रादीनाम् अलौकिकम् आर्षज्ञानम् आह। पित्रादीनाम् इत्युक्ते यदा पितरः अमृताः देवताः रक्षाः अथवा पिशाचाः एतेषां तत्र शक्तिविषये तत्र दर्शयितुं तदपि आगममूलकमस्ति, अर्थात् तेषाम् अलौकिकम् आर्षज्ञानमस्ति, तद् अलौकिकमस्ति तत् ज्ञानं, तद् लौकिकं नास्ति तद्। तर्हि तद् दर्शयित्वा एतदपि ज्ञानम् एवमेव आर्षज्ञानं भवति इति वक्तुं प्रतिपादयितुं तद् अदृष्टजन्यमस्ति प्रतिपादयितुम् आचार्यः एतादृशीम् अवतारिकां कृत्वा तत्र पश्यतु अलौकिकस्यापि आर्षज्ञानस्य अलौकिकस्य किम् आगममूलकत्व उपपादनाय आगममूलकत्वविवरणाय प्रतिपादनाय अदृष्टविशेषजन्यत्वम् आख्यातुम्। अदृष्टविशेषजन्यत्वम् अर्थात् अदृष्टं नाम एक प्रमाणं, ततः विशेषजन्यत्वम् आख्यातुम् अदृष्टविशेषजन्यं पित्रादिलौकिकम् आर्षज्ञानम्। अदृष्टविशेषम् अर्थात् अदृष्टविशेषात् जन्यम् योग्यं भवति इति पित्रादीनाम् अलौकिकज्ञानम् आह इति तत्र पित्रादीनाम् अलौकिकज्ञानविषये प्रतिपादयितुम् आरभते। तत्र एवमस्ति, वयम् एतस्य पदच्छेदं पश्यामः। प्रत्यक्षम् अनुमानं च व्यतिक्रम्य व्यवस्थिताः पितृरक्षपिशाचानां कर्मजा एव सिद्धयः इति अस्ति पदच्छेदः। प्रत्यक्षम् अनुमानं च व्यतिक्रम्य व्यवस्थिताः पितृरक्षपिशाचानां कर्मजा एव सिद्धयः इति पदच्छेदः। तत्र अन्वयं पश्यामः। प्रत्यक्षम् अनुमानं च इति अर्थात् प्रत्यक्षप्रमाणे अनन्तरं पुनः अनुमानप्रमाणे च, अर्थात् एतद्वयम् अतिरिच्य व्यतिक्रम्य इत्युक्ते तद् एतम् अपेक्षया प्रत्यक्षम् उल्लङ्घ्य अथवा अनुमानम् उल्लङ्घ्य इत्यर्थः। व्यतिक्रम्य व्यवस्थिताः इत्युक्ते लौकिक प्रत्यक्ष अनुमान अगोचरत्वेन, अर्थात् एतत् प्रत्यक्षेणापि गोचरं न भवति, अनन्तरम् अनुमानेन च गोचरं न भवति। तदेव तत्र विवरणं किमस्ति, लौकिक प्रत्यक्ष अनुमान अगोचरत्वेन लोकप्रसिद्धाः इति तत्र एवमस्ति। अर्थात् प्रत्यक्षेणापि गोचरं नास्ति, प्रत्यक्षगोचरमपि नास्ति, अनुमानगोचरमपि नास्ति, तादृश तदेव व्यतिक्रम्य व्यवस्थिताः इति। प्रत्यक्षम् अनुमानं च व्यतिक्रम्य व्यवस्थिताः लोकप्रसिद्धाः पितृरक्षपिशाचानां सिद्धयः इति। पितृरक्षपिशाचानां सिद्धयः तद् किमस्ति, पितॄणां रक्षसां पिशाचानां च सिद्धयः। सिद्धयः इति, सिद्धयः इत्युक्ते तत्र एवम् आशयः। यदा उदाहरणाय केचन किं तत्र अप्रत्यक्षः भूत्वा कोऽपि वा मान्त्रिकरूपेण एतेषां सिद्ध्या अप्रत्यक्षः भूत्वा अशरीरिरूपेण वार्तालापं कर्तुं, तत्र यः करोति तं न दर्शयितुं न शक्नोति, सः अन्तर्धानं करोति स्वयम्। एतत् सर्वं कियद् विश्वासयोग्यमस्ति इति अहं न जानामि, परन्तु एतादृश शक्तयः सन्ति इति केचन वदन्ति। अहं न जानामि अस्मिन् विषये, तेन कारणेन मम अत्र एवं पूर्णरूपेण एतादृशविषये बहु आनुकूल्यं नास्ति, परन्तु तथा उच्यते। पुरातनकाले केचन एवम् अन्तर्धानं कुर्वन्ति अथवा केचन एवं कुर्वन्ति। यदा एक किमपि पेटिका भवति, तत् कीलितं भवति, परन्तु तस्य अन्तः किमस्ति इति वक्तुं शक्नुवन्ति इत्यादि। यदा एकः प्रकोष्ठः कीलितः अस्ति, बहिः स्थित्वा तस्य अन्तः किमस्ति इति वक्तुं शक्नोति इति तादृशसिद्धयः भवन्ति इति केचन वदन्ति। तदेव दर्शनम्, अन्तर्धानम् इत्यादि सिद्धयः। एतद् प्रत्यक्षेण वा अनुमानेन वा समर्थनं कर्तुं वयं न शक्नुमः। किञ्चित् भिन्नमस्ति एतत्, एतत् विशिष्टसिद्धिः अस्ति। तदेव गृहान्तस्थितवस्तुविषयकदर्शनम् अन्तर्धानादयश्च इति तत्र वदति। पश्यतु, कुड्यादीनाम् अवयवविभागम् अन्तरेव, अर्थात् कुड्यादीनां यदा पेटिका इत्यादि कुड्यादिकं भवन्ति, अवयवविभागम् अथवा कारणं तत्र उद्घाट्य अन्तः एवम् आगत्वा गृहान्तस्थितवस्तुविषयकं दर्शनं, कुड्यादीनाम् अवयवविभागमन्तरैव, अर्थात् वयम् एतद् यदा प्रकोष्ठः भवति कुड्यादीनां किं भवति, अवयवविभागमन्तरैव, तद् भिन्नं भिन्नं न कृत्वा एव तस्य अन्तः किमस्ति इति गृहान्तस्थितवस्तुविषयकं दर्शनं। पुनः अन्तर्धानादयश्च, यदा एवं तिष्ठति शीघ्रम् अन्तर्धानं भवति, पुनः न दृश्यते, अशिरीरूपेण वार्तालापं करोति इत्यादि इत्यादि पितृरक्षपिशाचानां याः सिद्धयः भवन्ति, यतः वस्तुतः कर्मजाः भवन्ति, कर्मजाः एव भवन्ति इत्यर्थः। कर्मजाः एव भवन्ति इत्युक्ते कर्माधीन अदृष्टशक्तिविशेषेणैव भवति इत्यर्थः। तत्र एवं भवति। एकनिमेषः, दूरवाणी। अदृष्टविशेषसिद्धाः एव सन्ति इत्यर्थः। कर्माधीन अदृष्टविशेषसिद्धाः एव सन्ति इत्यर्थः। तत्र एवं तर्हि तत्र वस्तुतः किमपि लाजिक् नास्ति, तत् प्रत्यक्षं नास्ति। यदा अन्तर्धानं भवितुं का शक्तिः अस्ति इति प्रत्यक्षं नास्ति। यदा बहिः स्थित्वा गृहस्य अन्तः किं किमस्ति इति वक्तुं शक्यते इत्यपि वस्तुतः तदपि प्रत्यक्षेण न भवति, प्रत्यक्षदर्शनं तु न भवति, अनुमानेनापि न करोति, तद्विहाय अन्यत् किमपि अस्ति। तर्हि अन्तर्धाने वा भवतु, एवमेवम् अन्तः यत्किमपि वस्तुविशेषः अस्ति तस्य दर्शनं बहिः स्थित्वा वा भवतु, एतत् सर्वं वस्तुतः कथं भवति इत्युक्ते एतत् प्रत्यक्षेण वा अनुमानेन न भवति, एतत् किञ्चित् कर्माधीन अदृष्टविशेषसिद्धाः एव भवन्ति इत्यर्थः। अर्थात् किञ्चित् अदृष्टम् इति तस्य उच्यते, तत् कर्माधीनमस्ति, तद् सर्वेषां न भवति, तदा विशिष्टं किञ्चित् ज्ञानं भवति इत्यर्थः अदृष्टम् इति। एवम् एतत् किमर्थम् इत्युक्ते एवमेव ऋषीणामपि यत् ज्ञानमस्ति तत् कीदृशं भवति, तपस्साध्य अदृष्टजन्यम् इति भवति। आचार्यः अत्र एवं ऋषीणामपि आगमविषयकं यत् ज्ञानमस्ति अत्र लिखितमस्ति, ऋषीणामपि यत् ज्ञानं किमस्ति, तपस्साध्यम् इति, तद् तपसा लभ्यते, तपसा साध्यं, तपस्साध्यम्। अनन्तरम् अदृष्टजन्यम् इति भवति, तपस्साध्यम् अदृष्टं नाम प्रमाणेन भवति तद् अदृष्टजन्यम् अस्ति, अदृष्टाद् उत्पन्नं भवति तत्, तदेव अदृष्टजन्यम् इति। अदृष्टो नाम प्रमाणं तस्मात् जन्यं न प्रत्यक्ष अनुमानजन्यम् इत्यर्थः। अर्थात् ऋषीणां यद् आगमज्ञानमस्ति, ऋषीणामपि यद् ज्ञानमस्ति तदप्यागमपूर्वकम् इति वयं पूर्वम् उक्तवन्तः। ऋषीणामपि यत् ज्ञानं तदप्यागमपूर्वकम् इति वयं पूर्वकारिकायां पठितवन्तः। तर्हि अत्र तदेव उच्यते, अत्र ऋषीणां यत् ज्ञानं भवति तद् अदृष्टजन्यं न प्रत्यक्षानुमानजन्यम् इति भावः। तत्र एवमस्ति। तद् एवं यदा वयम् इदानीमपि अस्मिन् कालेपि वस्तुतः एतत् सर्वं किञ्चित् पुरातनकालस्य श्रद्धा एतस्य विषयस्य आधारः। वस्तुतः आधुनिके काले एतद् किं कियत् भवति इति अहं न जानामि। यदा अस्माकं ग्रामेषु अपि मम बाल्यकाले अहं श्रुतवान् अस्मि, कस्यापि भूतबाधा अभवत् इति किमपि वदति इति, अनन्तरं सा प्रवचनादिकं करोति, प्रेडिक्षन्स् करोति इत्यादिकं मया श्रुतं दृष्टं च एवमेव जनाः कुर्वन्ति। तत्सर्वं वस्तुतः एवमस्ति, केवलं सामान्यजनानां या शक्तिः नास्ति तादृशी काचित् शक्तिः केषाञ्चन जनानां विशेषतया भवति। तत् इदानीन्तनकालेपि भवन्ति केचन विशेषशक्ति, काश्चन विशेषशक्तयः भवन्ति। तर्हि पुरातनकाले तत् किं वदति, तत्र पितृबाधः अस्ति, रक्षोबाधः अस्ति इत्यादिकं वदन्ति। तर्हि एवं तद् दर्शितं, तद् कियद् अस्ति इति न, तस्मिन् विषये न। परन्तु अस्माभिः किं स्वीकर्तव्यम् अस्याः कारिकायाः अथवा अस्मात् श्लोकात्? आर्षज्ञानं, यद् ऋषीणां यत् ज्ञानं भवति आर्षज्ञानं, तद् ऋषिपरम्परया प्राप्नोति, तद् वस्तुतः प्रत्यक्षं नास्ति। प्रत्यक्षार्थं यदा पश्यतु प्रमाणानां प्रत्यक्षप्रमाणाय तत्र किमस्ति, प्रत्यक्षस्य लक्षणं किमस्ति, इन्द्रियार्थसन्निकर्षजं ज्ञानं प्रत्यक्षम् इति तर्कसङ्ग्रहे। इन्द्रियार्थसन्निकर्षजं ज्ञानं प्रत्यक्षं भवति, इन्द्रियार्थसन्निकर्षं भवति। यत्र इन्द्रियार्थसन्निकर्षः न भवति तत् ज्ञानं प्रत्यक्षं नास्ति। यदा पूर्वोक्तप्रकारेण यत् ज्ञानं भवति, यदा गृहस्य अन्तः किमस्ति अथवा ऋषीणां बहुषु विषयेषु ज्ञानं, त्रिकालदर्शिनः ऋषयः, तेषां यत् ज्ञानं भवति तद् किं नास्ति, इन्द्रियार्थसन्निकर्षजं नास्ति। इन्द्रियार्थसन्निकर्षं नास्ति इति कृत्वा तद् प्रत्यक्षम् इति वक्तुं न शक्नुमः। अनन्तरम् अनुमानं नाम किमस्ति? अनुमानं नाम साहचर्यज्ञानजन्यमस्ति। अनुमितिकरणम् अनुमानम् इति अनुमानलक्षणम्, अनुमितिकरणम् अनुमानम्। अर्थात् तत्र साहचर्यज्ञानजन्यम् अस्ति। यत्र यत्र वह्निः तत्र तत्र धूमः, क्षम्यतां, यत्र यत्र धूमः तत्र तत्र वह्निः, तत्र सहचरितत्वं दर्शयति। यथा महानसः इति, तत्र यत्र यत्र धूमः भवति तत्र तत्र वह्निः अस्ति इति किं भवति, साहचर्यज्ञानं भवति। सर्वदा सहचरति इति साहचर्यज्ञानं भवति। यत्र साहचर्यज्ञानं भवति, यत्र साहचर्यज्ञानं भवति तत्र अनुमानं भवति। अत्र तदपि नास्ति, यत्र साहचर्यज्ञानमपि नास्ति, तर्हि तेन आर्षज्ञानम् अनुमानेनापि लभ्यं नास्ति। अर्थात् आर्षज्ञानं किं साहचर्यज्ञानजन्यं नास्ति इति कृत्वा अनुमानं न, किमर्थं नास्ति, तद् प्रत्यक्षमपि नास्ति। पुनः उपमानमिति अस्ति एकं प्रमाणं, तदपि नास्ति। उपमानस्य किमस्ति, सदृशज्ञानजन्यमस्ति। उपमानं नाम किमस्ति, सदृशज्ञानजन्यमस्ति। सदृशज्ञानजन्यं, यदा गोसदृशो गवयः इति तर्कसङ्ग्रहे गोसदृशो गवयः इति वदन्ति, तत्र उपमानज्ञानं भवति। यः गवयः, गवयः इति पशुविशेषः, तत्र गवयः तं कोऽपि न जानाति, तर्हि कथं विवरणं करोति, गोसदृशः इति, गौ इव अस्ति एषः पशुः इति, तर्हि तत्र उपमानं दर्शयति। तत्र किमस्ति? उपमानस्य आधारः नाम किमस्ति? उपमानस्य किं लक्षणं? सदृशज्ञानजन्यम् उपमानम्। अत्र सादृश्यमपि दर्शयितुम् अन्यत् किमपि नास्ति। तत्र सदृशजन्यता नास्ति इति कृत्वा उपमानेन अपि नास्ति। तेन कारणेन आगमः एव प्रमाणम्। अत्र आगमो नाम शब्दः, आगमो नाम अस्माकं शब्दः। तत् पूर्वमेव मया प्रतिपादितमस्ति। आगमः नाम तदप्यागमपूर्वकम् इति। तर्हि एतावदुक्त्वा तत्र अदृष्टविषये तावदेव उच्यते। तदनन्तरं पुनः अग्रे वयं गच्छामः। अग्रे इदानीम् एतदेकं लघु प्रकरणमस्ति। आगमविषयः एकया कारिकया प्रतिपादितः। तदनन्तरं पुनः एका कारिकया अदृष्टप्रयोजनमपि, अदृष्टं नाम प्रमाणमपि उक्तम्। आगमप्रमाणं तु ठीक है, सम्यक् अस्ति। अदृष्टविषये भवन्तः निर्णयाधिकारिणः। तत्र इदानीन्तनकाले तस्य कियत् अस्ति, परन्तु विशेषसिद्धयः भवन्ति इति अहं जानामि। तादृश कुत्रचित् एवमेवं श्रूयते किञ्चित्, परन्तु तत्सर्वं भूतबाधा वा प्रेतपिशाच इत्यादि विषयेषु मम श्रद्धा नास्ति। तेन कारणेन अहं न अङ्गीकरोमि, परन्तु किञ्चित् कदाचित् केषाञ्चन जनानां भवति, तद् भवति, न भवति इति अहं न वदामि। अस्तु, एनिवे, तर्हि तां कारिकाम् उक्त्वा वयम् इदानीम् अग्रे गच्छामः। मम जलं स्वीकर्तुं गतवान्। अद्य आदिनं भाषणमेव आसीत् प्रातःकालतः। अस्तु, तर्हि पुनरेकवारं पठित्वा वयम् अग्रे गच्छामः। अहं पठामि। इदानीन्तनकारिकाः किञ्चित् सरलकारिकाः, अधिकविवरणस्य आवश्यकता नास्ति। पठामः। प्रत्यक्षमनुमानं च व्यतिक्रम्य व्यवस्थिताः पितृरक्षपिशाचानां कर्मजा एव सिद्धयः। इदानीम् एतावत् पर्यन्तम् उक्त्वा अग्रिमविषयः, इति कारिकाद्वयं, तत्र एष विषयः समाप्तः। तदनन्तरम् अहम् एकैकं विषयम् अग्रे अग्रे वदन् अस्मि। इदानीं वयं अस्माकम् अग्रिमः विषयः चर्चायाः 37 कारिकातः आरभ्य 43 कारिकापर्यन्तम् एतत् सर्वं भवताम् एकैक विषयः अस्ति, एकः निबन्धः। 37 तः आरभ्य 36, 37, 38, 39, 40, 41, सप्तकारिकाः आगमस्य श्रेष्ठतां प्रतिपादयति। अर्थात् आर्ष वेदमूलक आर्ष आगमस्य श्रेष्ठतां प्रतिपादयति। आगमस्य श्रेष्ठता इति विषयः। 37 to 43 कारिकापर्यन्तं, 43 कारिकापर्यन्तम्। वयं गच्छामः 37 कारिका पठामः। आविर्भूतप्रकाशानां आविर्भूतप्रकाशानां अनुपप्लुतचेतसाम् अनुपप्लुतचेतसाम् अतीतानागतज्ञानम् अतीतानागतज्ञानम् प्रत्यक्षान्न विशिष्यते प्रत्यक्षान्न विशिष्यते। पुनरपि एकवारम् आविर्भूतप्रकाशानाम् आविर्भूतप्रकाशानाम् अनुपप्लुतचेतसाम् अनुपप्लुतचेतसाम् अतीतानागतज्ञानम् अतीतानागतज्ञानम् प्रत्यक्षान्न विशिष्यते प्रत्यक्षान्न विशिष्यते। तद् प्रथमम् इदानीम् अस्ति। तत्र इदानीं वस्तुतः अहं पूर्वमेव तद् उक्तवान्, तत् किञ्चित् तस्य अवतारिका यथा पूर्वमपि उक्तवान् अहं। किम् आर्षज्ञानं तु किमस्ति, एतदेव तस्य पूर्व अवतारिका इदानीं मया उक्तं। किमस्ति, आर्षज्ञानं न प्रत्यक्षम्, आर्षज्ञानं न आनुमानिकम्, आर्षज्ञानम् उपमानेनापि साधयितुं न शक्यते। इदानीं मया उक्तं किमस्ति, ननु आर्षज्ञानं न प्रत्यक्षं किमर्थं, तत्र इन्द्रियार्थसन्निकर्षजत्वं नास्ति। अनन्तरं न आनुमानिकं, तर्हि तदपि तत्र अनुमानजन्यमपि नास्ति, प्रत्यक्षजन्यमपि नास्ति। तदनन्तरं पुनः एतदपि नास्ति, किं नास्ति, उपमानजन्यमपि नास्ति इत्यपि उक्तं। तर्हि पुनः किं भवति एतत्, तस्मिन् विषये कुत्रचित् स्थापनीयं खलु, एतस्य कुत्रचित् करणीयं। तर्हि किं भवति एतदिति तत्र शब्द, तत्र किमस्ति, तत्र तेन कारणेन प्रत्यक्षं नास्ति, अनुमानं नास्ति, उपमानमपि नास्ति। अनन्तरम् एवं शब्देन प्रतिपादितम् इति शब्दोऽपि नास्ति। अर्थात् तत्र एवमपि वक्तुं न शक्नुमः वयं, कारणं वयम् अस्माकं पुरतः ते आगत्य न उक्तवन्तः, तेन कारणेन तदपि नास्ति। तर्हि किं भवति एतत्, एतेषां ऋषीणां ज्ञानं तर्हि कीदृशं भवति? न प्रत्यक्षं, न अनुमानं, न उपमानं, न शब्दः। तर्हि कीदृशं भवति एतेषां ज्ञानम् इति विषये कुत्रचित् स्थापनीयमस्ति खलु, कुत्रचित् वक्तव्यं स्थापनीयम् एतत् इति कृत्वा तत्र अग्रिमः श्लोकः आविर्भूत प्रकाशानाम् अनुपप्लुत चेतसाम् अतीत अनागत ज्ञानं प्रत्यक्षात् न विशिष्यते इति तत्र पदच्छेदः। कथं पदच्छेदः, एकवारं पुनः पश्यतु। किञ्चित् दीर्घशब्दाः सन्ति। आविर्भूत प्रकाशानाम् अनुपप्लुत चेतसाम् अतीत अनागत ज्ञानं प्रत्यक्षात् न विशिष्यते इति। उपप्लुतानि इति वदन्ति। उपप्लुतं नाम रजस्तमोभिः आक्रान्तम् इत्यर्थः। रजोगुणेन तमोगुणेन च आवृतम् इत्यर्थः। आक्रान्तम् इत्युक्ते आवृतम् इत्यर्थः। न उपप्लुतम् अनुपप्लुतम् इति उच्यते। न उपप्लुतम् अनुपप्लुतम्। न उपप्लुतानि चेतांसि येषां अर्थात् न उपप्लुतानि चेतांसि येषां ते अनुपप्लुतचेताः इति विग्रहवाक्यम्। अर्थात् येषां चेतांसि मनः हृदयं रजस्तमो गुणैः आवृतं नास्ति ते अनुपप्लुतचेताः तेषाम् इति षष्ठी अनुपप्लुतचेतसाम् इति। अर्थात् येषां चित्तं रजोगुणेन वा तमोगुणेन वा अभिभूतं नास्ति ते ऋषयः, ते एव अनुपप्लुतचेताः। न उपप्लुतचेताः अनुपप्लुतचेताः तेषामिति षष्ठी बहुवचने अनुपप्लुतचेतसां विशेषणमस्ति। कस्य विशेषणमस्ति? तत्र नास्ति तद्, तदस्माभिः योजनीयमस्ति ऋषीणाम् इति। येषां ऋषीणाम् इति वयं किञ्चित् अन्वयपूरणाय तत्र शब्दयोः द्वयोः पदयोः अध्याहारं कुर्मः। तर्हि अनुपप्लुतचेतसां येषां ऋषीणां, तर्हि ऋषयः कीदृशाः? अनुपप्लुतचेताः, अर्थात् तेषां चित्तं रजोगुणेन वा तमोगुणेन वा अभिभूतं नास्ति, पूर्णरूपेण सत्त्वगुणसम्पन्नाः ते, सत्त्वगुणसम्पन्नाः ते। तर्हि तादृश ऋषयः अनुपप्लुतचेतसः चेताः। पुनः द्वितीयं तेषां विशेषणमस्ति आविर्भूतप्रकाशानामिति। इति कीदृशाः भवन्ति? आविर्भूतः प्रकाशः ज्ञानम्, अत्र प्रकाशः इत्यस्य ज्ञानम् इत्यर्थः। आविर्भूतः प्रकाशः इत्युक्ते आवरणरहितं ज्ञानम् इत्यर्थः। आविर्भूतप्रकाशः नाम, आविर्भूतप्रकाशो नाम आवरणरहितज्ञानिनः ज्ञानं येषां ते। आवरणरहितज्ञानं नाम किमस्ति? आवरणरहितज्ञानं नाम अज्ञानरूपी आवरणं तेषां नास्ति ज्ञाने। अज्ञानरूपम् आवरणं भवति चेत् ज्ञानं न प्रकाशते। तेन कारणेन वयं वदामः खलु, अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः इति। कारणम् अज्ञानमिति एकम् आवरणं भवति, कस्य उपरि भवति? ज्ञानस्य उपरि। तेन ज्ञानं न प्रकाशते। एतेषां ऋषीणां रजोगुण तमोगुण अभिभूतत्वं नास्ति इति कृत्वा तेषां सात्विकं ज्ञानमस्ति। तपसा तत् कथं प्राप्नोति? तपसा क्षीणकल्मषाणाम् इति। तपसा क्षीणकल्मषाणां, तेषां पूर्णकल्मषं तपसा गतं पापं, पापः कल्मषं नाम पापः इत्युक्ते पापः नाम रजस्तमो गुणैः यदज्ञानं तद् तपसा गतम्। इदानीं तेषाम् आवरणरहितः प्रकाशः अस्ति, आविर्भूतप्रकाशः इत्युक्ते तेषाम् आवरणरहित प्रकाशः ज्ञानं तेषां भवति। तादृशानाम् आविर्भूतप्रकाशानाम् इति। तर्हि विशेषणद्वयं किं किमस्ति? अनुपप्लुतचेतसाम् आविर्भूतप्रकाशानां येषां ऋषीणाम्, येषां ऋषीणाम् इति अस्माभिः योजनीयम्, येषां ऋषीणाम्।